ఓం శ్రీమాత్రే నమః. ఓం హరి ఓం. శ్రీ దుర్గా సప్తశతి 6వ అధ్యాయము ఉత్తర చరిత్రము ధూమ్రలోచన వధ. ధ్యానం. ఓం నాగాదీశ్వర విష్టరాం ఫణిఫణోత్తం సోరు రత్నావళీ భాస్వదేహలతాం దివాకర నిభాం నేత్రత్రయోద్భాసితాం మాలాకుంభకపాల నీరజకరాం చంద్రార్ధచూడాం పరాం సర్వజ్ఞేశ్వర భైరవాంక నిలయాం పద్మావతిం చింతయే. ఓం ఋషిరువాచ इत्याकन्यवचो देव्याः स धूतोमर्षपूरितः समाचष्ट समागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यमाकर्ण्य सुरराट् ततः सक्रोधः प्राह दैत्यानामधिपं धूम्रलोचनम् हे धूम्रलोचना त्वं स्वसैन्यपरिवारितः तानय बलादुषां केशाकर्षणविह्वलां तत्परित्राणदः तच्चिद्यदि ओषिष्यते परः स हन्तव्यो मरो वापि यक्षो गन्धर्व एव वा. ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचनः पुरतः षष्ट्या सहस्राणामसुराणां द्रुतं ययौ स दृष्ट्वा तां ततो देवीं तुहिनाचलसंस्थितां जगाद्योच्चैः प्रयाहीति मूलं शुम्भनिशुम्भयोः न चेद्वृत्त्याद्य भवति मद्भक्तारमुपैष्यति ततो बलान्नयाम्येष केशाकर्षणविह्वलां. देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेवं ततः किं ते करोम्यहम्. उवाच इत्युक्तः सोऽभ्यधावत्तामसुरो धूम्रलोचनः ओङ्कारेणैव तं भस्मच्चाकाराम्बिका ततः अथ क्रुद्धं महासैन्यमसुराणां तथाम्बिका ववर्ष सायकैश्रीक्षणैस्तथा शक्तिपरस्वधैः ततो धूटसटः कोपात् कृत्वा नाथं सुभैरवम् पपातासुरसेनायां सिंहो दिव्या स्ववाहनः काञ्चित्करप्रहारेण दैत्यानास्येन चापरान् आक्रम्य चाधरेणान्यान् स जघान महासुरान् केषाञ्चित् पाटयामास नखैः कोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्न बाहुशिरसः कृतस्तेन तथा परे पपौजरुधिरं कोष्ठाधन्येषां धूतकेसरः क्षणेन तद्फलं सर्वं क्षयं नीतं महात्मना तेनाकेशिरेण देव्या वाहनेनातिकोपिना. श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं च क्षयितं कृत्स्नं देवी केसरिणा ततः चुकोपदैत्याधिपतिः शुम्भः प्रसुरिताधरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्ड बलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु केशेष्वकृष्य बद्ध्वा यदि वः संशयो युधे तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यतां तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्य तां बद्ध्वा गृहीत्वा तामथाम्बिकाम्. ओम इति श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये शुम्भनिशुम्भ सेनानि धूम्रलोचनवधो नाम षष्ठोऽध्यायः. उवाच श्लोकाः एवम् एवमादितः.